शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा
कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः वृषभाक्षो वृषप्रियः शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा शुभांगः शान्तिदस्रष्टा कुमुदः कुवलेशयः कुमुदः कुवलेशयः कुमुदः कुवलेशयः गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता गोहितो गोपतिर्गोप्ता वृषभाक्षो वृषप्रियः